लक्ष्मी पद्मावतीभ्यां सहितं वेङ्कटेशं नन्नम्ये। सुप्रभातम्। अद्य कार्यशालायाः एकादशे दिने वयं समुपस्थिताः स्मः। वाराणसीतः डॉक्टर श्रीराम महोदयाः अस्मान् बोधयन्तः सन्ति दिनद्वयात्। एवमेव अद्यापि ते एव अस्मान् बोधयन्ति। स्थानप्रमाणपर्यन्तं पाठितमस्ति। अद्य स्थानप्रमाणं निरूप्य समाख्यामपि समाप्य अङ्गद्वैविध्यनिरूपणमपि अद्य प्रायः भविष्यति। आचार्यान् अनुरुन्धे कृपया अस्मान् अनुगृह्णन्तु इति। वासुदेव कालेशमार्थचतुष्टयं स्थाप्यते गुणसम्पन्नम् अनन्तभजनप्रियं रूपिणं वन्दे गुरुमानन्दरूपिणम्। यत्पर्यन्तं जातं श्लोकपर्यन्तं जातं। पाकन्तु पचिरेवाह तावत्पर्यन्तं जातं। तथा च समाख्या न सम्बन्धवाचिका। समाख्या इति यत् प्रमाणमस्ति तत् सम्बन्धं बहुधा उक्तं। समाख्या सम्बन्धं न बोधयति तो किं प्रमाणं बोधयति? स्थानप्रमाणं बोधयति। स्थानं सम्बन्धं होत्रचमसः इत्यादिका तो वैदिकी समाख्या। अग्रे निरूपणं क्रियते। समाख्यायाः वैविध्यं तत्र होत्रचमसः इति वैदिकी। तया समाख्यया निषादस्तपति शब्दवत् न षष्ठ्यर्थ संबंधवाचिका। अर्थ संबंधवाचिका न भवति। होतुः चमसः होत्रचमसः इति निरूपणं। चमसः होत्रचमसः। होतुः इति का विभक्ति? षष्ठी। षष्ठी विभक्तेः अर्थः कः? संबंध। संबंध सामान्यम् अर्थः। संबंधस्य संबंधरूपस्य अर्थस्य वाचिका न भवति इति निरूपणं। किमर्थं? समाख्या निषादस्तपति शब्दवत् न षष्ठ्यर्थ संबंधवाचिका। अर्थः अस्ति संबंधः। तादृशसम्बन्धं न वदति। वैदिकी समाख्यापि न वदति। किमर्थम्? अग्रे निरूपणं कृतं, पूर्वमपि कृतं, अग्रेपि निरूपणं। दृष्टान्तः दत्तः। कः? निषादस्तपति शब्दवत्। निषादानां स्तपतिः निषादस्तपतिः। षष्ठाध्याये प्रथमपादे कश्चन न्यायः अस्ति। कः न्यायः? निषादस्तपतिन्यायः। विधिवाक्यमस्ति एतया निषादस्तपतिं याजये। विधिवाक्यम् अवगतं वा? निषादस्तपति निषादस्तपतिः इति पदस्य प्रयोगः कृतः। तस्य अर्थः कः इति विचारणीयम्।
खलु यागस्य विधानं कृतं तमुद्दिश्य तेन यागः कर्तव्यः निषादस्तपतिः यत्र निषादपदार्थः कः इति विचारः निषादपदम् अर्थः लोके प्रसिद्धः अस्ति निषादः निषादः नाम यादः निषादः अयं श्लोकः प्रसिद्धः खलु अनिषादप्रतिष्ठात्वम् तत्र समासः कः इति तेन अर्थः ज्ञायते समासभेदे अर्थभेदो तदर्थं किं कृतं निषादानां स्थपतिः इति व्यासो वा अथवा निषादश्च असौ स्थपतिः कर्मधारयो वा निषादानां स्थपतिः इति तत्पुरुषस्य निषादानां स्थपतिः एवं द्विधा विग्रहः भवितुमर्हति निषादानां स्थपतिः इति एकम् अथवा निषादश्च असौ स्थपतिः समासभेदे सति अर्थभेदो कः अर्थः स्वीकर्तव्यः इत्युक्ते पूर्वपक्षिणा उक्तं निषादानां स्थपतिः इति व्यासं कृत्वा स्थपतिः नाम राजा नायकः निषादानां स्थपतिः किमर्थं त्रैवर्णिकस्य वेदाध्ययने अधिकारोऽस्ति तस्मात् अधिकारः तस्मात् वेदाध्ययने वेदाध्ययनं कृतवान् इत्युक्ते सः विद्यावान् जातः विद्यावतः श्रौतकर्मणि यागादिषु अधिकारनिरूपणावसरे कस्य अधिकारः इति अर्थी समर्थो वान् समर्थः शक्तिमान् वान् वान् विद्यावान् ज्ञानवान् यजते ज्ञानं केन लभ्यते वेदाध्ययने तर्हि वेदाध्ययनं कृत्वा ज्ञानं सम्पाद्यते तर्हि कः यः वेदाध्ययनं अधिकारः वेदाध्ययनं कः कृतवान् त्रैवर्णिकः कृतवान् ब्राह्मण क्षत्रिय वैश्येषु ये भवन्ति ते वेदाध्ययनं अनन्तरं किं जातं निषादानां व्याधानां स्थपतिः नायकः इत्युक्ते त्रैवर्णिके कश्चित् भवेत् सर्वं विचिन्त्य पूर्वपक्षिणा उक्तं निषादानां स्थपतिः इति समासं त्रैवर्णिकेषु विचारः सिद्धान्तिना किमुक्तं निषादश्च असौ स्थपतिः किमर्थं तत्र षष्ठ्यर्थः यः सम्बन्धः सः लक्षणया वक्तव्यः सम्बन्धबोधकं किमपि लक्षणया सम्बन्धः वक्तव्यः लक्षणा स्वीकृता इत्युक्ते कश्चन यत्र लक्षणां विना वाक्यार्थः कर्तुं शक्यः तत्र लक्षणा परिहार्य मनुमा लक्षणां विना वाक्यार्थः भवितुमर्हति तर्हि लक्षणा न तर्हि कथम् इत्युक्ते निषादश्च असौ स्थपतिः एवं कर्मधार्यः स्वीकृत्य लक्षणायाः अपेक्षा किमर्थं तद्बोधकपदमपि अस्ति निषादस्तपतिः निषादः एव स्थपतिः अतः तर्हि त्रैवर्णिकभिन्नोऽपि व्याधः नाम त्रैवर्णिकभिन्नः त्रैवर्णिकः तेषु यः नायकः तस्य अधिकारः एवं निषादानां स्थपतिः निषादस्तपतिः
एवं तर्हि किं जातम् इत्युक्ते तस्मिन् न्याये किमुक्तं लक्षणा परिहार्या इत्युक्तं खलु तदेव उक्तं लक्षणादिकं स्वीकृत्य निषादस्तपति शब्दवत् षष्ट्यर्थसम्बन्धवाचिका न इति तत्पुरुष अर्थात यौगिकपदं सम्बन्धं नापि वाक्यवत् तद्बोधि वाक्यं किं करोति वाक्यार्थः कथं ज्ञायते सर्गमर्यादा शाब्दबोधस्य सर्वेषां पदार्थानां बोधकं पदं न भवति तर्हि किं पूर्वमुक्तं ह्यः उक्तं भवति अतः वाक्यवत् न तद्बोधिका सम्बन्धबोधिका नास्ति किमर्थं तस्याः पदत्वेन समाख्या नाम किं यौगिकं पदं वाक्यं नास्ति वाक्यं भिन्नं पदसमूहः वाक्यम् एतत् केवलं पदं यौगिकं पदं समाख्या नाम यौगिकः शब्दः इति लक्षणं शब्दः नाम पदं जातं तदेव उक्तं तस्याः समाख्यायाः पदत्वेन अप्रमाणत्वा प्रमाणं न भवति प्रमाणं किं करोति ज्ञानं जनयति प्रमाकरणं प्रमाणं केवलम् एकं पदं शाब्दबोधवत् ज्ञानं न जनयति केवलं गजः आसन्दः उच्यमाने किं अतः एतद् अप्रमाणं भवति तर्हि क्या समाख्या भवतु समाख्यायां विभागद्वयम् लौकिकी इति उच्यते पौरोडाशिकम् इत्यादि समाख्याः तु अतिदुर्बलाः पौरोडाशिकम् इत्याख्यां स्वीकुर्मः नाम लौकिकसमाख्यां स्वीकुर्मः सम्बन्धबोधकत्वं सम्बन्धं किमर्थं इतोपि दुर्बला अस्ति लौकिकत्वेन पुरुषप्रत्ययसापेक्षत्वम् एतत् किं पौरोडाशिकमिति लौकिकी लोके प्रयुक्ता समाख्या वेदे नास्ति अतः पुरुषप्रत्ययसापेक्षत्वं नाम ज्ञानं यः प्रयोगं कृतवान् सः कस्मिन् अर्थे प्रयोगं कृतवान् इति अस्माभिः ज्ञातव्यं खलु तस्य मनसि किमस्ति ज्ञानं इत्यादिकं कस्मिन् अर्थे सः प्रयुक्तवान् इत्यादिकं विचिन्त्य अस्माभिरपि अर्थः स्वीकार्यो भवति यथा चाग्नेयः इत्युक्तम् आग्नेयो नाम किम् अग्निसम्बद्धं खलु इत्यर्थः अग्निसम्बद्धं किमपि भवितुमर्हति पार्श्वे चाग्नेयः अष्टाकपालः इति अष्टाकपालप्रयोगात् अग्निसम्बद्धः पुरोडाशः इति ज्ञायते नो चेत् किम् अग्निसम्बद्धं यत्किमपि भवितुम् आज्यं वा अतः पुरुषप्रत्ययसापेक्षत्वं कान्तरस्यापि अपेक्षा अस्ति इदानीं इत्यादिकं सर्वं ज्ञातव्यं पुनः पौरोडाशिकम् इति कं वदति कमर्थं काण्डगोचरत्वे पौरोडाशिकं काण्डम् तादृशकाण्डं वदति भागं वदति काण्डगोचरत्वेन तत्तत् पदार्थ अगोचरत्वा पदार्थं साक्षात् न वदति केवलं भागं वदति पदार्थान् न वदति काण्डवाचकत्वमपि न काण्डत्वेन तर्हि वेदभागं तत्त्वेन वदति वा काण्डत्वेन वेदकाण्डं वदति परन्तु काण्डत्वेन न वदति तर्हि कीदृशरूपेण किन्तु पौरोडाशिकत्वादिना पौरोडाशसम्बद्धतया वदति केवलं वेदभागत्वेन न वदति पौरोडाशसम्बद्धवेदभागत्वेन न हि एकाहैनी शब्दः द्रव्यवाचकः पूर्वतनम् एतत् पूर्वमागतं खलु
स्वागतम्। सोमक्रयणावसरे किं क्रियते? करुणया चाक्ष्या काहिन्या भवा सोमं क्रीणाति इति वाक्यं। तेन किं क्रियते? सोमक्रयणावसरे किं द्रव्यं देयम् इति। किं देयं? धनं देयं वा? किं देयं? बहु देया भवति। मार्गे गच्छति तं स्वीकृत्य केशनानि दत्तानि करुणया। नाम लाल कलर, लाल रंग, करुणा, सवर्ण, सवर्णीया गौः देया भवति। अनन्तरं पिङ्गाक्षा, पिङ्गाक्षी नाम पिङ्गलवर्ण नेत्रयुता स्यात्। ब्लैक आई, ब्राउन आई तादृशं। अनन्तरम् एकाहायिन्या, एकाहायिनी, एकाहायिनी नाम आयनं याः सा एकाहायिनी। आयनं नाम संवत्सरः। कः संवत्सरः याः भवति सा इत्यर्थः। तदेव उक्तं किं न हि एकाहायिनी शब्दः द्रव्यवाचकः। एकाहायिनी शब्दोऽपि साक्षात् द्रव्यं न वदति। किं वदति? अपि तु गोत्वेन तद्वदति खलु। द्रव्यवाचको नास्ति साक्षात्, अपि तु गोत्वरूपेण वदति। किं तर्हि एकाहायिनीत्वे, एकाहायिनी द्रव्यत्वेन वदति। गोत्वे एकाहिनी रूप गोत्वेन वदति। एकसंवत्सरीय गां वदति। तदर्थं तादृशविशेषणं तत्। एकम् आयनं नाम कः अर्थः? विशेषणं भवति। तर्हि तत्त्वेन वदति। न हि एकाहायिनी शब्दः द्रव्यवाचकोऽपि गोत्वेन न तद्वदति न इति पूर्वं। किं तर्हि एकाहायिनीत्वे गोत्वेन न वदति। केवलं गौः इति न। किमर्थम्? एकाहायिनी इति सः विशेषवत्सरं वदति, एकाहायिनीत्वेन वदति। इदानीं यथा अस्ति धनं स्वीकृत्य खलु। वर्णं स्वीकृत्य अपि वक्तुं शक्यते। कदाचित् सा किं करोति? आसन्दः, रूप आसन्दः, कथं आकारः एव प्रकारान्तरेण पदार्थः एकः। एवमपि गोत्वेन वदति वा अथवा एकाहायिनीत्वेन वदति? एकाहायिनीत्वेन, गोत्वेन। गो शब्दः गोत्वेन वदति, एकाहिनी शब्दः एकाहिनीत्वेन। एवं स्थानविनियोगे तु पदार्थयोः विशेषपुरस्कारेण एव सम्बन्धः प्रत्यक्षप्रमाणप्रति बहुधा उक्तं। स्थानप्रमाण पदार्थयोः पदार्थद्वयं इत्यतः विशेषपुरस्कार विशेषरूप एव सम्बन्धः प्रत्यक्षप्रमाणप्रतिपन्नः। प्रत्यक्षतया किमर्थं? वाक्यद्वयं अतः प्रत्यक्षरूपेण तयोः पदार्थयोः। किमर्थम्? अङ्गविधायकवाक्यमेकं पार्श्वे एव विधायकवाक्यं, वाक्यद्वयम् एकत्र पठितम्। अतः तयोर्मध्ये सम्बन्धः प्रत्यक्षतया वाक्यद्वयमस्ति। बहुधा उक्तं खलु। अतश्च समाख्याम् उपलभ्य नूनम् अनयोः पदार्थयोः सम्बन्धः अस्ति इति यावत् कल्प्यते। समाख्याप्रमाणेन किम् इत्युक्ते तयोर्मध्ये सम्बन्धः अस्ति इति कल्पनीयं भवति।
भवत्या पृष्टं घ्या समाख्यया साक्षात् विनियोग वा सम्बन्ध अपेक्षा नास्ति वा इति समाधानं किम् अतश्च समाख्याम् उपलभ्य यदा समाख्या प्रमाणेन विनियोगः क्रियते तदा नूनं निश्चयेन अनयोः पदार्थयोः पदार्थद्वये किमस्ति सम्बन्धः अस्ति इति यावत् कल्प्यते कल्पना कर्तव्या नाम स्थानकल्पना कर्तव्या स्थानकल्पनां कृत्वा किं कर्तव्यं प्रत्यक्षप्रतिपन्नेन सम्बन्धेन परस्परम् आकाङ्क्षा द्वयोर्मध्ये किं जातं सम्बन्धः अस्ति इति अनन्तरं किम् आकाङ्क्षा उत्थापनीया खलु आकाङ्क्षा उत्थापनीया इति प्रकरणं कल्पनीयं स्थानद्वये आकाङ्क्षा प्रकरणं प्रत्यक्षप्रतिपन्नेन सम्बन्धेन परस्परम् आकाङ्क्षा तदभावे च सम्बन्ध अनुपपत्ते आकाङ्क्षां न यदि उत्थापयामः तदा किं भवति सम्बन्धः कः इति न ज्ञायते खलु केवलं सार्थके मध्ये सम्बन्धो नास्ति चेत् प्रकरणं भवति वा प्रकरणं न भवति अङ्गाङ्गीभावोऽपि न तर्हि किं प्रकरणं कल्प आकाङ्क्षा उत्थापनीया कल्पितसम्बन्धेन च यावत् इतरत्र आकाङ्क्षादिकल्पना तावत् अन्यत्र आकाङ्क्षया वाक्यादिकल्पनया विनियोगः क्रियते इति सिद्धं स्थानस्य समाख्यातः प्राबल्यम् उक्तं कल्पितसम्बन्धेन समाख्यया सम्बन्धस्य कल्पना स्थानस्य कल्पना तावता किं क्रियते सम्बन्धः विद्यमान स्थानं प्रमाणं करोति साक्षात् प्रकरणं कल्पयति नाम समाख्यया यावता कालेन सम्बन्धः क्रियते स्थानस्य कल्पनावसरे पूर्वमेव किं क्रियते स्थानेन प्रकरणकल्पना क्रियते एकं अग्रे गच्छति एकं पदम् अग्रे स्थानं प्रमाणं समाख्या तदेव उक्तं क्रियते इति सिद्धं स्थानस्य समाख्यातः नाम स्थानं पदं जट् स्थानं समाख्या विलम्बेन वदति सः स्थानं अत एव शुन्धनमन्त्रः स्थानायपात्राङ्ग पाठसादेशात् न तु पौरोडाशिकसमाख्यया पुरोडाशपात्राङ्गम् इदानीम् उदाहरणं दीयते अग्रे अग्रे गम्यताम् नेक्स्ट् एतत् पूर्वं नेक्स्ट् अग्रे नास्ति तर्हि अनन्तरं प्रदर्शय अत एव शुन्धनमन्त्रः स्थानायपात्राङ्गम् शुन्धनमन्त्रः नाम शुन्धध्वं दैत्याय कर्वणि मन्त्रस्य अर्थः कः पात्रशोधनार्थं स्थानं यदा क्रियते अनन्तरं पात्रं यदा रिक्तं भवति तदा प्रक्षालनीयं पात्रद्वयमस्ति यागे दर्शपूर्णं पात्रम् इन्द्रं पयसः पात्रमस्ति पात्रमस्ति नाम किं स्थानायं तर्हि स्थानायपात्रमस्ति पात्रमस्ति एकं जातम् अनन्तरं पुरोडाशपात्रमस्ति किमर्थम् अग्निशोडाशयागः अपि दर्शपूर्णमासयागीयः यागसम्बद्धः यागः खलु पुरोडाशपात्रमस्ति स्थानायपात्रं पुरोडाशपात्रं स्थानायपात्रं पात्रद्वयं मन्त्रः अङ्गं भवति पूर्वं बहुत्र दृष्टं मन्त्रः अङ्गं मन्त्रस्य अङ्गत्वम्
मन्त्रः अङ्गं पात्रद्वयमस्ति षोडशपात्रं सान्नायपात्रं पात्रद्वयमस्ति अतः अङ्गं कः इति चिन्ता पात्रं भवति नाम षोडशपात्रस्य प्रक्षालनावसरे अयं मन्त्रः वक्तव्यः वा सान्नायपात्रस्य प्रक्षालनावसरे जातः अत एव शुन्धनमन्त्र अत एव नाम समाख्यापेक्षया स्थानं प्रबलम् इत्यर्थः शुन्धनमन्त्रः सान्नायपात्राङ्गम् अन्नायपात्रं अङ्गं भवति। अत्र किमस्ति प्रथमा एव अस्ति क्लेशेव नास्ति किं दीयते स्म शुन्धनमन्त्रस्य सान्नायपात्राङ्गत्वम् कष्टं शुन्धनमन्त्रस्य सान्नायपात्राङ्गत्वं खलु शुन्धनमन्त्रः सान्नायपात्राङ्गम् इत्युक्ते सान्नायपात्रम् इति अङ्गं सुलभम् प्रमाणं किं पाठसादेशात् पाठसादेशस्य उदाहरणं किम् आसीत् एकत्र पाठः इत्युक्तं विधायकवाक्यस्य एकत्र पठति मन्त्रद्वयं तेः एकत्र पठति ते उक्तं किं सान्नायपात्रम् अपि सान्नायपात्राणां यत्र विनियोगः दृष्टः मन्त्रः यत्र योः स्थानम् एक अतः स्थानप्रमाणेन सान्नायपात्रं प्रति न तु पौरोडाशिकम् इति समाख्यया समाख्यां स्वीकुर्मः चेत् का समाख्या पौरोडाशिकम् इति पौरोडाशिकसमाख्यायां समाख्यानुसारेण पात्रं स्वीकुर्मः दाशिकी पौरोडाशिकी इति पुरोडाशपात्रस्य समाख्या दुर्बला अतः पुरोडाशस्य पात्रस्य शोधनार्थम् अयं मन्त्रः न विनियुज्यते इत्यतः पुरोडाशपात्राङ्गं न पुरोडाशपात्रं प्रति अर्थं प्रबलप्रमाणमस्ति प्रबलप्रमाणं किं वदति सान्नायपात्रशोधनं कर्तव्यं सान्नायपात्रं प्रति अङ्गं अनन्तरं नेक्स्ट् अनन्तरं पूर्वतनं समाख्या नाम यौगिकः शब्दः द्विविधः त्रिविधः कथं गूढः यौगिकः योगरूढः खलु क्वचित् किं क्रियते योगरूढः यौगिकरूढः रूढः यौगिकः योगरूढः यौगिकरूढः इत्यपि इदानीं त्रयं स्वीक्रियताम् अलम् रूढः इत्यत्र उद्भित्पदं दीयते यौगिक वयं त्रयं स्वीकुर्मः पदं नाम किम् अवयवशक्तेः सापेक्षता यत्र नास्ति तं पदम् आसन्दा इत्यादि पदम् अवयवं अवयव अर्थः उच्यते सर्वं किं यत् पदं यौगिकं पदं नाम अवयवार्थस्य सापेक्षत्वम् अवयवशक्तेः सापेक्षा किं यौगिकं पदम् उदाहरणं पाचकः पाकं पाचकः अवयवशक्तेः अपेक्षा अवयवस्य अर्थः कः इति चिन्त्य अस्माभिः अर्थः उच्यते अतः तद् यौगिकम् एवं तादृशयौगिकपदमेव किं समाख्या पदं लिङ्गं
पदस्य सामर्थ्यं लिङ्गं यौगिकशब्दः अनन्तरं योगरूढं पङ्कजः इति शरीरपि अस्ति तं योगोऽपि अस्ति तत्र अपेक्षा सा च द्विविधा वैदिकी लौकिकी सा नाम समाख्या समाख्या द्विप्रकारिका की लौकिकी समाख्या तत्र तत्र नाम समाख्या विभागे होतुः चमसभक्षणाङ्गत्वं होतृचमसः इति वैदिक्या समाख्यया होतृचमसः इति वैदिकी समाख्या भवति किमर्थं वेदे प्रयुक्ता समाख्या वेदे प्रयुक्ता अतः वैदिकी समाख्या इति नाम चमसभक्षणं प्रति अङ्गं चमसः इत्युक्ते पात्रविषये चौकाकारेण भवति तस्मिन् पात्रे किं क्रियते पात्रस्यैव भक्षणं करोति वा सः होता राक्षसो चमसभक्षणाङ्गत्वं सः नाम पात्रविषये चमसं भक्षयति इति वा चमसपात्रे स्थितं सोमरसं भुङ्क्ते चमसभक्षणं प्रति अङ्गं भवति होता नाम पात्रे स्थितः सः होता अङ्गं तत् केन ज्ञायते वैदिकी समाख्याया समाख्या ज्ञायते अध्वर्योः तत्तत् पदार्थाङ्गत्वं लौकिक्या आध्वर्यम् इति समाख्यया इति अध्वर्योः तत्तत् पदार्थाङ्गत्वम् आध्वर्यवम् इति समाख्या अस्ति लौकिकी वेदे प्रयुक्ता समाख्या याज्ञिकैः प्रयोगः कृतः वेदगतकाण्डस्य न पदार्थस्य न वेदभागं वदति तत्र किमस्ति लौकिक्या आध्वर्यम् इति समाख्यया अध्वर्योः तत्तत् पदार्थाङ्ग काण्डे पठितः यः पदार्थः अस्ति तं प्रति अङ्गं पदार्थं प्रति अङ्गं भवति अध्वर्यो नाम अध्वर्युना सः पदार्थः चत्वारः ऋत्विजः भवन्ति तत्र अध्वर्युना किं किं षोडाशिककाण्डे प्रजानाम् अनुष्ठानम् एतत् सर्वं होत्रा न कर्तव्यम् तदेवं निरूपितानि शेपतः इत्यादीनि षट् प्रमाणानि एवं षट् शेपतः तारो नास्ति अनन्तरम् अङ्गद्वैविध्यम् अग्रे गम्यताम् एतत् सहकृतेन विनियोगविधिना समिदादिभिः उपकृत्य दर्शपूर्णमासाभ्यां यजेत एवं रूपेण यानि विनियुज्यन्ते तान्यङ्गानि द्विविधानि अङ्गं कीदृशमङ्गं द्विविधम् एतत् सहकृते निरूपणं जातं भौतिकप्रमाणानाम् एतत् सहकृते नाम इत्यादिभिः उपकारं षड्भिः प्रमाणैः उपकारं स्वीकृत्य नियोगविधिना अस्ति अयं सुलभं विनियोगविधिः भिन्नां प्रमाणानाम् उपकारं स्वीकृत्य समिदादिभिः उपकृत्य समित् नाम किं प्रयाजविशेषः नाम प्रयाजादीनाम् अङ्गानां प्रयाजादीनाम् उपकारम् उपकृत्य उपकारं स्वीकृत्य दर्शपूर्णमासाभ्यां यजेत मासयागेन मासयागः प्रधानयागः तं प्रति प्रयाजः प्रयाजानां प्रयाजजन्यम् उपकारं स्वीकृत्य प्रधानयागः दर्शपूर्णमासयागः करोति फलं यच्छति यदा यथा स्वीकुर्मः
एवं रूपेण यानि विनियुज्यन्ते तेषां समिदादीनां प्रयाजादीनां विनियोगः क्रियते तानि अङ्गानि तादृशम् अङ्गं नाम अलङ्काररूपेण सर्वं प्रयाजः दर्श तादृश अङ्गस्य वैविध्यम् प्रकारद्वयमस्ति किं सिद्धरूपाणि क्रियारूपाणि सिद्धरूपं क्रियारूपम् इति क्रियाभिन्नं सर्वं सिद्धं क्रिया नाम किं क्रिया नाम का अतः एवं जनम् इत्यादिकमस्ति तस्य स्थापनम् आहुतिदानं लघुक्रियाः भवन्ति तादृशक्रिया क्रिया अतिरिक्तं यदस्ति सर्वं सिद्धरूपे तत्र सिद्धरूपाणि जातिद्रव्यसङ्ख्यादीनि सिद्धरूपमङ्गम् अङ्गस्य सिद्धरूपस्य अङ्गस्य जातिः द्रव्यं जातिः नाम गोत्वम् इत्यादिकं मीमांसायां जातौ एवं जातिः गोत्वम् अनन्तरं द्रव्यं द्रव्यं किं दधिः इत्यादिकं द्रव्यम् अनन्तरं संख्या एकत्वसंख्या क्रिया नास्ति खलु एतद् दधि क्रिया भवति वा एकत्वं क्रिया भवति वा क्रिया न भवति सर्वं सिद्धम् तानि च दृष्टार्थानि येभिः अपूर्वं नास्ति पुण्यं नास्ति अदृष्टं नास्ति किं लभ्यते इत्युक्ते दृष्टार्थानि अर्थः नाम प्रयोजनं नाम दृष्टप्रयोजनं खलु एकत्वस्य स्वीकारेण किम् एकः यजमानः आगम् अनुगतं नयति खलु सप्तदशाः सत्रमासीरन् सप्तदश क्या किं न्याय एकं पुस्तकम् आनयतु पुण्यं भवति वा प्राप्तिर्भवति इदं फलं क्रियारूपाणि द्विविधानि क्रियारूपमङ्गं द्विप्रकारद्वयम् किं गुणकर्माणि प्रधानकर्म नाम कम् इत्यर्थः स्थानापेक्षया भिन्नं स्थानातिरिक्तं शब्दप्रयोगादपि ज्ञायते एकं प्रधान एतत् अप्रधानं कर्म प्रधानं कर्म एतद् तदपेक्षया अमुख्यं कर्म एतान्येव सन्निपत्योपकारकाणि आराधोपकारकाणि च उच्यन्ते गुणकर्मणः नाम किं सन्निपत्योपकार एवं प्रधानकर्मणः नाम किम् आराधोपकार केवलं नामभेदः विष्णु अनन्तरं किम् उच्यते नारायणः वेङ्कटेशः नामभेदः किमर्थं भवति कुतः भवति नाम गुणमाश्रित्य न भेदे सति नामभेदः नारायणः नाम किमर्थं जले वसति सर्वं व्याप्नोति इति तद्वदेव गुणकर्म नाम गुणमाश्रित्य आगतं प्रधानं नाम अप्रधानं तत् प्रधानमस्ति इत्यतः प्रधानकर्म एवमेव सन्निपत्योपकारकम् उपकारं जनयति कथम् उपकारं जनयति सन्निपत्य खलु तत्रैव पतित्वा तर्भूय यागस्वरूपम् उत्पाद्य
यागेन साकं मिलित अतः सन्निपत्योपकारकम् इति आरात् उपकारकम् उपकारं जनेति परन्तु आरात् दूरात् दूरे स्थित्वा उपकारं जनेति अतः आरात् उपकारकम् इति भेदः नामविभेदः आरादुपकारकानि च इति उच्यन्ते तत्र कर्माङ्गद्रव्यादि उद्देशेन विधीयमानं कर्म सन्निपत्योपकारकम् कर्माङ्गद्रव्यादि उद्देशेन विधीयमानं कर्म कारकस्य लक्षणं दीयते पूर्वं किमुक्तं गुणकर्म इत्युक्तं प्रधानं न भवति अनन्तरं यागस्वरूपादेति पत्या उपकारं जनयति तर्हि लक्षणं किम् कर्माङ्गद्रव्यादि उद्देशेन विद्यमानं कर्म कर्म नाम क्रियाविशेष विद्यमानं विद्यमानं नाम रहने वाला एक काम इस तरह का एक तरह का कर्माङ्गद्रव्यादि उद्देशेन कर्मणः अङ्गं यद्द्रव्यं द्रव्य कर्म द्वे यागस्य द्वे रूपे द्रव्यं द्रव्यं देवता च कर्मणः अङ्गं किं द्रव्यं तदेव उक्तं द्रव्यादि द्रव्य देवता किं वा देवतादिकं वा कर्मणः ये अङ्गं यदस्ति तदुद्दिश्य कर्म उद्दिश्य नास्ति कर्मणः अङ्गं यद्द्रव्यं तदुद्दिश्य तद् न जुहोति होमस्य अङ्गं तादृश यागस्य अङ्गं तादृश तादृश कर्माङ्गद्रव्यं व्रीह्यादिकम् उद्दिश्य विधीयमानं कर्म कर्माङ्गद्रव्य तादृश प्रोक्षणम् एवं कर्माङ्गद्रव्याद्युद्देशादिकं सन्निपत्योपकारकं खलु यथा अवघातप्रोक्षणात् उदाहरणं दत्तं घातः भवति प्रोक्षणं भवति इत्यादिकं भवति अवघात प्रोक्षणादिः अवघातः कीदृशम् अङ्गं सन्निपत्योपकारकं घातः उपकारकम् एवं प्रोक्षणं सन्निपत्योपकारकं किमर्थं कर्माङ्गद्रव्यादि उद्देशेन विहितं अतः अङ्गं तादृशव्रीहिम् उद्दिश्य विहितम् अवहनं व्रीहीन् अवहन्ति उद्देशेन विहितं व्रीहि केवलम् आपणस्थव्रीहि गृहे विद्यमान कर्मणः अङ्गभूतः अस्ति व्रीहि कर्मणः अङ्गं यत् तादृशव्रीहि अवहननम् अतः अवहननं सन्निपत्योपकारकम् एवं प्रोक्षणादिः प्रोक्षणं व्रीहिमुद्दिश्य प्रोक्षणं कुर्मः प्रोक्षणं नाम किं जलेन एवं प्रोक्षणम् अवोक्षणं नाम किं प्रोक्षणं प्रोक्षणं कीदृशमङ्गं सन्निपत्योपकारकं कर्माङ्गद्रव्यमस्ति तादृशव्रीहिना अतः प्रोक्षणं तच्च दृष्टार्थम् अदृष्टार्थं दृष्टादृष्टार्थं भागत्रयम् किमिति दृष्टार्थम् अदृष्टार्थं दृष्टादृष्टार्थं मम अर्थः नाम प्रयोजनं प्रयोजनम् अथवा अदृष्टप्रयोजनम् अथवा प्रयोजनं प्लस् अदृष्टप्रयोजनं तस्य किं फलम् अवहननस्य दृष्टं फलं खलु किमर्थम् अवहनने कुट्टने क्रियमाणे अवहनने क्रियमाणे किम् अपूर्वं भवति इदानीं मन्दिरं प्रति नमस्कारं कुर्मः किमपि एकम् एपल् आगत्य पतति वा छायां वा अपेक्षिताः
ते अङ्काः आगत्य पतन्ति वा तर्हि दृष्टं तो द्रष्टुं तत्र तादृशस्थाने अदृष्टं वा त्वं पतति वा तादरूपेण नास्ति खलु यदि नमस्कारः क्रियते टक् इति नास्ति खलु तर्हि दृष्टफलं किमपि नागतम् अदृष्टम् इति पुण्यम् अदृष्टं तर्हि अत्र किम् आवाहनं कुर्मश्चेत् किं भवति तादृशं पुण्यं वा विचारः आवाहनं सः नियमादृष्टं परन्तु साक्षात् फलं विमोक्ष निकलता है चावल है चावल मिलता है क्या है दृष्ट अनन्तरं न्यायः अस्ति फलकल्पना यत्र दृष्टफलं भवति तत्र अदृष्ट न्यायः किमर्थं तस्य प्रत्यक्षस्य प्राबल्यमस्ति कल्प्ययोर्मध्ये सिद्धस्य प्राबल्यं प्रत्यक्षस्य दृष्टफलम् इत्यतः दृष्टफलमेव एवम् आवाहनस्य अनन्तरं ते उक्तं दृष्टार्थम् अवघातादि अवघातः अदृष्टार्थं प्रोक्षणादिः प्रोक्षणं कुर्मः कि भगवान के लिए फूल चढ़ क्या है कुछ बदलता है क्या रंग क्या होता है क्या होता है बड़ा क्या है क्या बोलना है अदृष्टम यदा कुर्मः वहननं यदा कुर्मः तदा किं भवति दोषाणां निर्मूलनं भवति सर्वं किं फलम् अत्र तु तादृशं फलम् आकारपरिवर्तनम् अत्र यदा प्रोक्षणं आकारे परिवर्तनं यथा व्रीहि तर्हि किं फलं न तर्हि किं फलमेव नास्ति वा कीदृशं फलं दृष्टं नास्ति तदेव उक्तम् अदृष्टार्थं प्रोक्षणादिकम् अदृष्टं दृष्टादृष्टार्थं पशुपुरोडाशयागादिः पशुपुरोडाशयागः इति कश्चन पशुयागे भवति साक्षात् शब्दं तौ यमानः दाशयाग यद्दैवत्यः पशु दाशाः यागे भवति यागः भवति दाशयागः यागीया या देवता तादृशतां संस्कृतायं पुरोडाशयागः पुरोडाशयागः क्रियते अन्यत् किं फलं नास्ति आग्नेययागस्य किं पुरोडाशयागो स्वर्गात् अत्र अस्य पुरोडाशयागस्य पृथक् फलं न अङ्गभूतः यागः तर्हि किं करोति देवतां पूर्वमुक्तं कर्माङ्गद्रव्यादि उद्देश्य केवलं द्रव्यमुद्दिश्य इति नोक्तम् आदि उद्देश्य आदिशब्देन तथापि स्वीकृतं अत्र किं क्रियते अनेन देवतायाः संस्कारः अतः एतत् किं दृष्टार्थम् अदृष्टार्थं च दृष्टार्थं नाम दृष्टफलकम् एवम् अदृष्टफलकम् एतद् भवति किं भवति पशुपुरोडाशयागः तस्य विवरणं कथं दृष्टफलं कथं तद्धि द्रव्यत्यागांशेन अदृष्टं देवतोद्देशेन द्रव्यत्यागं कुर्मः इदानीं भोक्तव्यं नैवेद्यं यदा कुर्मः तत्र किमपि वैचित्र्यं भवति वा
तत् पायसं जातम् इति दृष्टः यागे क्रियमाणे जन्मम यागः क्रियते यागे क्रियमाणे अदृष्टं ते उक्तं द्रव्यत्यागांशेन अदृष्टम् अंश द्रव्यत्यागः इति एकः अंशः देवतोद्देशेन च देवतास्मरणं दृष्टं करोति देवतोद्देशेन देवतास्मरणं पशुपुरोडाशयागः किं करोति अयं पुरोडाशयागः देवतायाः संस्कारं जनयति संस्कारः कदा कथम् इत्युक्ते देवतायाः स्मारणं देवता स्मर्यता भवति एकवारं स्मरणमेव एकं कार्यं खलु तस्य फलं किम् इत्युक्ते दृष्टफलं देवता स्मृता यथा वेदाध्ययनं क्रियते भवति वा लभ्यते अर्थज्ञानम् एक न्यूज़ अदृष्टम मिलता है क्या पुण्य अर्थज्ञान मिलता है ज्ञान मिलता है तर्हि कस्यापि अध्ययनं कुर्मः लभ्यते अर्थज्ञानं लभ्यते तद्वदेव देवतास्मरणं नाम अर्थज्ञानं वेदाध्ययने सति अर्थज्ञानम् एवं एतादृश यागस्य अनुष्ठानानन्तरं देवता स्मृता किं यागीया पशुयागीय देवता तेन तर्हि सः कीदृशफलविशेषः इदमेव च आश्रयीकर्म इति इतोपि अपरं नाम किम् आश्रयीकर्म कीदृशं कर्म सन्निपत्योपकारकेषु यदस्ति तादृश आश्रयीकर्म अर्थसङ्ग्रहे अन्यथा उक्तं किं सन्निपत्योपकारकं सर्वं सन्निपत्यो आश्रयीकर्म इत्युक्ते अस्मिन् ग्रन्थे तु केवलं किं तत्र चित्रं दर्शितं तादृष्टार्थं यदस्ति तदेव आश्रयीकर्म अंशः संपूर्णं सन्निपत्योपकारकं संपूर्णम् आश्रयीकर्म अनन्तरं तच्च सन्निपत्योपकारकं द्विविधं प्रकारद्वयमस्ति कारकस्यापि प्रकारद्वयं किम् उपयोक्ष्यमाणार्थम् उपयुक्तार्थं पूर्वम् उपयुक्तं तद्विषये भवति चेत् उपयुक्तार्थम् इति उच्यते उपयोक्ष्यमाणार्थं नाम अग्रे उपयोगः भविष्यति उपयोक्ष्यमाणार्थं देवस्य कृते मालां समर्पयति माल्यमिति पार्श्वे स्थाप्यते खलु तत्र तत् किं जातम् उपयुक्तसंस्कारः जातः मालायाः उपयोगो जातः श्वः पूजा भविष्यति तदर्थं माला आनीय स्थापिता अस्ति खलु कथं स्थाप्यते खलु तत्र प्रोक्षणादिकं क्रियते जलसिञ्चनं क्रियते तत् किम् उपयोक्ष्यमाणसंस्कारः किमर्थं श्वः उपयोगः क्रियते उपयोक्ष्यते खलु अतः एवं प्रकारद्वयमस्ति सन्निपत्योपकारकेषु उपयुक्तसंस्कारः उपयोक्ष्यमाणसंस्कारः तत्र अवघातप्रोक्षणादि उपयोक्ष्यमाणार्थम् अवहननं कदा क्रियते पुडाशस्य पूर्वमेव क्रियते पुडाशस्य अर्थमेव क्रियते अनन्तरं यागः तर्हि यागे उपयुक्तः पुडाशस्य प्राप्तिर्भवति अवहननादिना तर्हि अवहननं उपयोक्ष्यमाणार्थम् उपयोक्ष्यमाणरूप अवघातप्रोक्षणादि प्रोक्षणम् अनन्तरं त्वं प्रति मालां समर्प्य अनन्तरं निर्माल्यं स्वीकृत्य प्रोक्षणं अस्ति पूर्वमेव प्रोक्षणं अतः उक्तम् उपयोक्ष्यमाणार्थं स्वतनम् उपयोक्ष्यमाण विहीनां यागे उपयोक्ष्यमाणत्वात्
किमर्थम् उपयोक्ष्यमाणसंस्कारः भवति इत्युक्ते अग्रे उपयोगो भविष्यति खलु। उपयोक्ष्यमाणः भवति व्रीहि, तदुद्दिश्य विहितं कर्म उपयोक्ष्यमाणरूप। प्रतिपत्तिकर्म इडाभक्षणादि उपयुक्त पुरोडाश संस्कारकम्। यदा यागस्य समाप्तिर्भवति अनन्तरं पुरोडाशस्य खलु, तत्र इडाभक्षणम्, इडा नाम पात्रविशेषः, इडा पात्रे विद्यमानस्य पुरोडाशस्य भक्षणम् इडाभक्षणम्। इडा पात्रं न राक्षसो न, इडाभक्षणं नाम इडा पात्रस्य इडा पात्रे स्थितस्य भक्षणं, तत् किं प्रतिपत्तिकर्म। किमर्थं? कार्यं समाप्तं, यागः समाप्तः, अनन्तरम् अवशिष्टमस्ति, तत् प्रतिपत्तिकर्म। अस्माभिः प्रसादस्य निर्माणं क्रियते, तदनन्तरं यागानन्तरं प्रसादः दीयते, सर्वं किं प्रतिपत्ति प्रतिपत्तिकर्म इडाभक्षणादि उपयुक्त पुरोडाश संस्कारकम्। अतः यः पुरोडाशः तस्य कृते सः उपयुक्तस्य आकीर्णकर्ता निवर्तकं कर्म प्रतिपत्तिकर्म। प्रतिकर ज्ञायते। तर्हि प्रतिपत्तिः नाम किम्? उपयुक्तस्य आकीर्णकर्ता निवर्तकं कर्म, उपयोगानन्तरम् इतस्ततः यत् पतितमस्ति तस्य निवारणार्थं बाधजनकं यदस्ति, बाधं जनेत्, तादृशबाधकस्य निवारणार्थं यत् कर्म क्रियते तदेव प्रतिपत्तिकर्म। आगतम् आगतं विषाणया कण्डूयते, अनन्तरं नीतासु दक्षिणासु चात्वाले कृषकाणां प्रास्यति, विषाणयाः चात्वालनामके गर्ते स्थापनम्, तत् किं प्रतिपत्तिकर्म। किमर्थं? विषाणयाः उपयोगो जातः, उपयोगः समाप्तः, अनन्तरं किं तदेव पतितमस्ति चेत् अनन्तरं पादे रन्ध्रं करोति कदाचित्, विषाणपत्रेव पतिता अस्ति चेत् तद् पादं बाधं जनेत्, तर्हि किं कर्तव्यं? निवारणं कर्तव्यम्। अतः एकत्र स्थाने स्थापनं किमस्ति? प्रतिपत्तिकर्म। तदेव उक्तम्, उपयुक्तस्य आकीर्णकर्ता निवर्तकं कर्म प्रतिपत्तिकर्म। उपयुक्तसंस्कारार्थञ्च संस्कारार्थत्वात् दुर्बलम्। तयोर्मध्ये प्रबलं किं दुर्बलं किम्? उपयुक्तं दुर्बलं वा उपयोक्ष्यमाणं दुर्बलं भवितुमर्हति? उपयुक्तं दुर्बलं वा उपयुक्तं प्रबलं वा? अस्माकं मते अर्थं तदपक्षं, परन्तु उपयोक्ष्यमाणं किं प्रबलं, तदेव उक्तम्, उपयुक्तसंस्कारार्थं च उपयोक्ष्यमाणसंस्कारार्थात् दुर्बलम्। उपयुक्तसंस्कारः दुर्बलः। किमर्थं भवति इति वा? इदानीं अनन्तरं चालनीयं, कथं स्थाप्यते? कवर् मध्ये बात्रूं प्रति किमर्थं चालनीयं? कथं नीयते? एकं चालितम् ऐरन् इत्यादिकं कृत्वा स्थापितमस्ति, तत् एवम् आनीय अग्रे उपयोक्ष्यमाणं किमर्थम्? आदरो भवति, मया श्वः दत्तं स्थापनीयं, श्वः कार्यं तस्य कार्यं भवति, तर्हि किं कर्तव्यम्? उपयोक्ष्यमाणसंस्कारे आदरो भवति, इच्छा भवति।
उपयुक्तं चेत् इण्डस्ट्रि लोके अनुभूतं बहुत्र अस्ति तादृशं उदाहरणं किम् एक केला लाए केला क्या क्या करेंगे ढंग से लाएंगे ठीक है नहीं खा लिए क्या क्या करेंगे फेंक देंगे आदर नहीं काम हो गया तो उतना आते वक्त चिल्का के साथ ठीक लाएंगे चिल्का को भी तदेव उक्तम् उपयुक्त संस्कारार्थं च उपयोक्ष्यमाण संस्कारार्थात् उपयुक्तस्य उपयुक्तापेक्षया उपयोक्ष्यमाणः उपयोक्ष्यमाणे अत्यादरा तत्रापि आदरो नास्ति इति नास्ति अति आदरो नास्ति अतः अत्यादरात् इत्युक्तम् इदानीं भगवन्तं प्रति किं कृतं माला समर्पिता अनन्तरं किम् आदरो नास्ति इति एवं किं न स्थाप्यते तथा आदरो नास्ति आदरो अस्ति परन्तु अति आदरो नास्ति विवक्षमाणविषये तादृश आदरः आदर आदार आद उक्तम् आदरः तादृश आदरः अत्र न अत्यादरात् अतः एव प्रायणीयनिष्कासे उदेनीयम् अनुनिर्वपति इत्यत्र निष्कासस्य निर्वापार्थत्वं दृष्टान्तः दत्तः कः दृष्टान्तः सोमयागे इष्टयाः भवन्ति काश्चन इष्टयाः भवन्ति प्रायणीया इति एका इष्टिः प्रायणीयनिष्कासे इत्युक्ते प्रायणीया इति अनन्तरम् उदयनीया इति अस्ति पूर्वं प्रायणीया भवति अनन्तरं कालान्ते उदयनीया भवति प्रायणीया इष्टिः उदयनीया ज्योतिष्टोमे प्रायणीयनिष्कासे इति निष्कासपदं निष्कासः नाम किम् यदा प्रायणीयार्थं द्रव्यं किञ्चित् निर्मितं चरुः तादृशद्रव्यस्य समाप्त्यनन्तरं किं पात्रे अवशिष्टं जलं संस्थाप्य पात्रं तथैव स्थापनीयं पात्रे लग्नं भवति खलु अन्नकणम् इत्यादिकं लग्नं भवति चरुकणं तत् तथैव संस्थाप्य जलं संस्थाप्य तथैव तस्य नाम निष्कासः प्रायणीयनिष्कासः तत्र किं कर्तव्यं प्रायणीयनिष्कासः स्थापनीयः किमर्थम् इत्युक्ते उदयनीयम् अनुनिरूपति अग्रे उदयनीयार्थं निर्वापः कर्तव्यः पाकः कर्तव्यः तदर्थं चरुः निर्मेयः अस्ति खलु अन्नं निर्मेयम् उदयनीययागार्थं तदर्थम् अयं एतत् जलविशेषः स्थापनीयः एतद् निष्कासः यः अस्ति सः स्थापनीयः तत् जलं स्थापनीयं खलु तर्हि कस्य संस्कारः निष्कासस्य संस्कारो वा अथवा पाकार्थः संस्कारो वा पाकः अग्रे भविष्यति निष्कासः पूर्वमेव जातः आदरः कुत्र भवति अग्रिमकर्मणि भवति अतः उदयनीयं प्रति संस्कारः इत्युक्तम् प्रायणीयनिष्कासेन उदयनीयं प्रति संस्कारो भवति प्रायणीयनिष्कासः उदयनीयनिर्वापार्थः न तु उदयनीयनिर्वापः प्रायणीयनिष्कासार्थः प्रायणीयनिष्कास के लिए उदयनी का अनुष्ठान उदयनी का जो पकाना जो काम है काम किस लिए प्रायणीय निष्कास के लिए नहीं प्रायणीय निष्कास है उदयनीय पाक के लिए तदेव उक्तम् इत्यत्र निष्कासस्य निर्वापार्थत्वम् एवं निष्कासः किमर्थः निर्वापार्थः अवगतं वा एतद् ज्ञातं वा प्रायणीयस्य अनुष्ठानानन्तरं पात्रे किञ्चित् जलं भवति प्रायणीयनिष्कासः अनन्तरमस्ति उदयनीयस्य पाकः कर्तव्यः उदयनीयपाकः तादृशनिष्कासार्थो वा अथवा निष्कासः उदयनीयपाकार्थो वा संशयः किं कस्य कृते इति विचारः अस्माकम् आदरः कुत्र अग्रिमकर्मणि तु भूतकर्मणि कर्म समाप्तं तत्र आदरो न भवति तर्हि प्रायणीयनिष्कासः एव उदयनीयार्थः
उदयनीय वाक्य के लिए प्रायणीय निष्कास है। तदेव उक्तम्। अनेन किं जायते? जायते उपयोक्ष्यमाण संस्कारे आदरो तस्य प्राबल्यमस्ति। न तु तस्य तदर्थत्वम्। कः अर्थः? न तु तस्य तदर्थत्वम्। तस्य तस्य नाम कस्य? उदयनीय अनुनिर्वापस्य उदयनीय अनुनिर्वापस्य न तदर्थत्वं प्रायणीय निष्कासार्थत्वं। पूर्वम् उक्तं खलु, पूर्वमेव अस्ति। किमस्ति? निष्कासस्य निर्वापार्थत्वं। निष्कासः निर्वापार्थः, न तु निर्वापः निष्कासार्थः। निर्वाप निष्कास के लिए नहीं, निष्कास निर्वाप के लिए। न तु तस्य तदर्थत्वं निष्कासस्य उपयुक्तत्वात्। अस्ति न तु तस्य तदर्थत्वं निष्कासस्य उपयुक्तत्वात्। निष्कासः उपयुक्तः, कार्यं समाप्तं, आदरो नास्ति खलु इति उक्तम् एकादशे। नाम एकादशे वादने वा 11 बजे एकादशे। एकादशे नाम किम्? एकादशी किम्? एकादशे तच्च सन्निपत्योपकारकम् आराधोपकारकात् बलीयः। पुनः प्राबल्यं कुत्र? पूर्वमुक्तं सन्निपत्योपकारकम् आराधोपकारकम् इति। धनकर्म गुणकर्म इति तयोर्मध्ये प्रबलं। सन्निपत्योपकारकं किमर्थम्? अग्रे विचारः चलति। ननु अवघातादि भवतु बलीयः, अवघातादिकं प्रबलं भवतु। किमर्थं? दृष्टार्थत्वात्। अवघातस्य फलं दृष्टार्थत्वात्। आराधोपकारकस्य अदृष्टार्थत्वात्। आराधोपकारकस्य फलं किम्? आराधोपकारकस्य उदाहरणं भवति प्रयाजः। प्रयाजस्य फलं अपूर्वम् इति स्वीकर्तव्यम्। अदृष्टार्थत्वात्। अदृष्टापेक्षया दृष्टं प्रबलं। तर्हि आवाहनरूप सन्निपत्कारकं प्रबलं। किमर्थं? दृष्टं फलं। नाम सर्वाण्यपि सन्निपत्योपकारकाणि प्रबलानि न भवन्ति। दृष्टे संभवति अदृष्टकल्पनस्य अन्यायः। फलं अदृष्टः फलं प्रबलम्। तर्हि तादृशदृष्टफलजनकं कर्म तदेव प्रबलम्। प्रोक्षणादि संयुपत्योपकारकं तु कथं बलीयः? प्रोक्षणरूपं यत् कारकमस्ति मध्ये दत्तं खलु, दृष्टम् अदृष्टं दृष्टादृष्टार्थम् इति। मध्ये दत्तम् अदृष्टं प्रोक्षणम् अर्थं यदस्ति। प्रोक्षणादि सन्निपत्योपकारकं तु कथं बलीयः? किमर्थं? प्रोक्षणस्य फलम् आराधोपकारकं, द्वयोः फलं उपकारकं खलु। अवच्छेदकावच्छेदेन वक्तुं न शक्यः। वक्तुं उभयोः अदृष्टार्थत्व अविशेष विशेषो नास्ति, समानता अस्ति। केन अंशेन? फलांशेन। तस्यापि अदृष्टं तस्यापि अदृष्टं, तयोः नाम सर्वस्यापि नास्ति, केवलम् अदृष्टरूपस्य किंच आराधोपकारकं साक्षात् प्रधानाङ्गम्। तस्य कृते किंचित् शब्दं कः अंशः? आराधोपकारकं किं भवति? प्रयाजः। प्रयाजः किं भवति? साक्षात् प्रधान, साक्षात् दर्शक अंगम भवति आराधोपकार। प्रयाजः साक्षात् प्रधानं प्रति तस्य अन्योद्देशेन अभिधानम्। किमर्थम्? अन्यं द्रव्यम् उद्दिश्य न विहितं, कर्मांग द्रव्यादि उद्देशेन न, केवलं तु प्रधानं प्रति। सन्निपत्योपकारकं तु अंगांगम
सन्निपत्योपकारकं किं? तस्य कृतेपि अङ्गम्। आराधोपकारकं प्रधानं प्रति अङ्गम्, सन्निपत्योपकारकं तं प्रत्यपि अङ्गम्। तर्हि किम्? इतोपि दुर्बलं किनि? सन्निपत्योपकारकं कारणं किम्? अङ्गाङ्गम्। प्रधानम माने वीसी, बाद में डीन जो है प्रधान के लिए हो गया, वीसी के डीन है, के नीचे आए फिर क्या हो गया? आराध उपकार क्या हो गया? जग में है, जग में आराध उपकार, हेड जग में के अदृष्ट सन्नि, हेड क्या है? जो ये भी नीचे, ये तो हेड क्यों, ठीक नहीं? उसके लिए बता रहे हैं अंगांगापेक्षया साक्षात अंगम बलीय, अंग अंग से या जो अंग है बल रहता, ठीक नहीं? साक्षात अंगम यदस्ति तत् प्रबलम। तत्र कश्चन न्यायः उक्तः अंगगुण विरोधे च तादर्थ्या, गुणम गुणः एवं प्रधान गुण मध्ये कस्य प्राबल्यम? प्रधान गुण, कुछ लोग क्या है आदमी है, ठीक है नहीं? ये भी कुछ उनके साथ भी कुछ जाने वाले कुछ रहते, ठीक नहीं? के साथ कुछ लोग में से साथ जो जाते हैं वो साथ वालों के लिए साक्षात यह बहुत प्रधान पुरुष सह प्रधान। प्रश्न अंगगुण विरोधे विरोधे गुण प्रधान गुणयोर, गुण विरोधे इति केवलं शब्दः अस्ति, अंगगुणयोर मध्ये विरोधो न, एकम् अंगगुणम् अपरमपि अंगगुणं तयोर्मध्ये विरोधो, अंगगुणः एकः अपरः प्रधानगुणः, अंगगुण प्रधानगुणयोर मध्ये विरोधः, एवम् अंगगुण विरोधे तादर्थ्या प्रधानगुणः प्रधानार्थः सः प्रधानगुणः वा प्रबलः। अवगतं वा? तर्हि किं स्वीकर्तव्यम्? आराधोपकारकं प्रधानाङ्गम्, एतत् अत्र अपूर्वं प्रोक्षणम् इत्यादिकं किमस्ति? प्रोक्षणम् इत्यादिकम् अङ्गम्, तर्हि आराधोपकारकमेव प्रबलं खलु? किमर्थम् एतत् प्रबलम् इत्युक्ते कारकम् एतत् दृष्टम् अदृष्टं तादृष्टात् प्रबलम् इति तत्र उच्यते। अत एव य इष्ट्या पशुना सोमेन वा यजेत सो अमावास्यायां पौर्णमास्यां वा यजेत इति अविशेषविधानेपि पर्वानुग्रहः सोमयागस्यैव तु दीक्षणीयादेः। अतः कथं सन्निपत्योपकारकस्य अन्यदपि उदाहरणं दत्तं तेन प्राप्तमस्ति। किं? य इष्ट्या पशुना सोमेन वा यजेत सो अमावास्यायां पौर्णमास्यां वा यजेत इति एकं वाक्यमस्ति। ये यागाः निर्दिष्टाः अनेन वाक्येन इत्युक्ते इः, अनन्तरं पशुयागः, अनन्तरं सोमयागः। सोमयागे किं भवति इत्युक्ते पशुयागोपि भवति, इष्टिरपि भवति, तेनीया प्रायणीया दीक्षणीया खलु? तर्हि किम्? इष्टि अङ्गं पशुः अपि अङ्गं, सोमयागः प्रधानः, एवं तादृशाः सन्ति। पर्वकाले अनुष्ठानं कर्तव्यं, पर्व नाम अमावास्या अथवा पूर्णिमा, तदा अनुष्ठानं कर्तव्यं। तदा कस्य अनुष्ठानं कर्तव्यम्? अङ्गानाम् अनुष्ठानं
अथवा प्रधानस्य अनुष्ठानं पर्वकाले कर्तव्यं। प्रधानस्यैव अनुष्ठानम् इति सोमयागस्यैव किमर्थम्? इदानीं विरोधः कथं भवति? पशुयाग पशुयागसम्बद्धः सम्बद्धः पूर्णिमा, पूर्णिमायां पशुयागः, एवं पूर्णिमायां सोमयागः इति आगतः। प्रधानगुणः पूर्णिमा, अङ्गगुणः अपि पूर्णिमा। पूर्णिमा मध्ये यदा यदा किं पूर्णिमा स्वीकर्तव्या, किं विशिष्टा पूर्णिमा स्वीकर्तव्या? सोमयागविशिष्टा पूर्णिमा एव स्वीकर्तव्या खलु। किमर्थं? प्रधानगुणः भवति पूर्णिमा, अतः प्रधानस्य अनुष्ठानमेव किमर्थं? प्रधानगुणः प्रबलः खलु। तदेव उक्तं पर्वानुग्रहः सोमयागस्यैव क्रियते। नाम किं? प्रधानगुणः एव एवम् आराधोपकारकं प्रबलं खलु, प्रधानस्य अङ्गम्। एतत् किम्? अमावास्यायां सोमयागः क्रियते, सोमयागं प्रति अमावास्या अङ्गम्। पशुयागः अमावास्यायां क्रियते, अमावास्या पशुयागं प्रति अङ्गं भवति। तर्हि अङ्गाङ्गं प्रबलं वा प्रधानाङ्गं प्रबलं वा इत्युक्ते प्रधानाङ्गं प्रबलं। तन्न्यायेन सोमयागस्य अनुष्ठानं कर्तव्यम्। अतः कथं सन्निपत्योपकारकस्य बलीयस्ति? अतः उच्यते नाम कृतः सत्यपि अदृष्टार्थत्व अविशेषे सन्निपत्योपकारकम् आराधोपकारकात् बली। भवता उक्तं तत् सत्यं, तादृशम् एव। तथापि अदृष्टार्थत्व अविशेषे सन्निपत्योपकारकस्य क्वचित् फलम्, आराधोपकारकस्य तु सर्वदा अदृष्टमेव फलम्। किम् अदृष्टार्थत्वम् इति? तथापि केशो नास्ति तत्। तथापि सन्निपत्योपकारकं किम्? आराधोपकारकात् बलीय। सन्निपत्योपकारकम् आराधोपकारकस्य प्रबलमेव। अतः उच्यते सन्निपत्योपकारकैः कर्मणि उपकार्य उपकारकयोः व्रीहि प्रोक्षणयोः सम्बन्धः वाक्यक्लुप्तः। वाक्येन ज्ञायते, वाक्येन वाक्यादिना ज्ञायते। वाक्यं लिङ्गं सन्निपत्योपकारकैः कर्मणि, सन्निपत्योपकारकं नाम इत्यादि वाक्येन तस्मिन् कर्मणि उपकार्य उपकारकयोः कार्यं किं, कारकः कः, तयोः नाम तत् किम् इति उपकार्य उपकारकयोः व्रीहि प्रोक्षणयोः दत्तं। व्रीहिः किं? व्रीहिः उपकार्यः, प्रथमस्य प्रथमं द्वितीयस्य द्वितीयम् इति पूर्वमागतं खलु यः, तथैव अन्वयः कर्तव्यः। उपकार्यः व्रीहिः, उपकारकः उपकारकं प्रोक्षणं, तयोः सम्बन्धः वाक्यक्लुप्तः। वाक्येन वाक्यमस्ति वा श्रुतिः अस्ति। वाक्यं नाम वाक्यक्लुप्तः सिद्धः, वाक्यान् नाम वाक्यादिना उपकारमात्रं कल्प्यम्। कीदृश उपकारः? अदृष्टरूप उपकारः इति उक्तं। दृष्टं वा अदृष्टं, तादृश उपकारः कः इति अस्माभिः कल्पनीयम्। स्थानविशेषं दृष्ट्वा कीदृश उपकारः, दृष्टोपकारो वा अदृष्टोपकारो वा। आराधोपकारकस्थले तु समिधो यजति इत्यादि स्थाने अस्ति। स्थले तु दर्शपूर्णमासयोः प्रयाज अनुयाजयोः सम्बन्धः कल्प्यः। दर्शपूर्णमासयोः प्रयाज अनुयाजयोः खलु। किमर्थं? दर्शपूर्णमासयागविधायकं वाक्यं भिन्नं, अनन्तरं प्रयाजयागविधायकवाक्यं वाक्यद्वयमपि भिन्नं। व्रीहीन् प्रोक्षति एकमेव वाक्यमासीत्, व्रीहीन् प्रोक्षति, पदभेदो अस्ति, वाक्यभेदो नास्ति। अत्र तु वाक्यभेदो अस्ति। अतः आराधोपकारकस्थले प्रयाजादिस्थाने दर्शपूर्णमासयोः प्रयाज अनुयाजयोः, अनुयाजः इति एकमङ्गं, त्रयो अनुयाजाः, पञ्चप्रयाजाः, त्रयः अनुयाजाः,
अनु पश्चात् यज्यते इति अनुयाज यागोत्तरं क्रियते प्रयाजस्य पूर्वं क्रियते तादृशाङ्ग प्रयाज अनुयाजयोः सम्बन्धः कल्प्यः खलु कल्पना कर्तव्या तयोर्मध्ये कः सम्बन्धः कल्प्यः उपकारोऽपि पश्यतु सम्बन्धोऽपि कल्प्यः उपकारोऽपि कल्प्यः द्वयं कल्पनीयम् आपतितं तत्र किमस्ति सन्निपत्योपकारकस्थाने सन्निपत्योपकारकस्थाने तु साक्षात् सम्बन्धः क्लिप्तः सिद्धः अस्ति किमर्थम् एकेन वाक्येन उपादानात् एकं वाक्यं पदार्थद्वयम् उपस्थापयति खलु अतः सम्बन्धः क्लिप्तः यः बहुधा उक्तं पदार्थद्वयं नाम कक्षायां केचन एकः नाम कश्चन अस्ति अवस्थितं तर्हि कश्चन एकेन वाक्येन उपात्तं तर्हि द्वयोर्मध्ये अत्र तु किमस्ति आरादोपकारकस्थाने आरात् शब्दे एव अस्ति दूरात् उपकरोति नास्ति खलु दूरे अस्ति एकेन वाक्येन न बोधितं यागः दर्शपूर्णं प्रधानयागः अन्येन वाक्येन बोधितः अङ्गं न बोधितत्वम् अतः सम्बन्धोऽपि कल्प्यः उपकारोऽपि कल्प्यः कल्पनाद्वयम् आगतम् आराधोपकारकस्थले कल्पनाद्वयं सन्निपत्योपकारकस्थाने एका एव कल्पना कल्पना प्रयुक्त गौरवम् आगतम् किमुक्तं कल्पना गौरवं यद् एव गुरुभूत दुर्बलम् किञ्च आराधोपकारकस्थले प्रकरणं विनियोजकं तैः किं कृतम् एतदनुसारेण अनुसारेण मम पक्षः श्रेष्ठः इत्यादिकं मम पक्षे एतदुदाहरणमस्ति खलु य इष्ट्या पशुना दर्शितवान् अनन्तरं प्रधानाङ्गम् इति बहु उक्तवान् तर्हि सिद्धान्तेनापि वक्तव्यं तदुच्यते किम् आराधोपकारकस्थलैः प्रकरणं विनियोजकं किं प्रमाणं विनियोजयति प्रकरणम् उभयाकाङ्क्षा अङ्गस्यापि आकाङ्क्षा अन्यः आकाङ्क्षा उभयाकाङ्क्षावशात् तयोर्मध्ये सम्बन्धः कल्प्यते तदेव उक्तं प्रकरणं विनियोजकं प्रकरणेन विनियोगः क्रियते इतरत्र नाम आराधोपकारकस्य अपेक्षया इतरत्र नाम अन्यत्र नाम तद्भिन्नस्थाने नाम सन्निपत्योपकारकस्थाने किं भवति इत्युक्ते उदाहरणं दीयते व्रीहिन् प्रोक्तं स्पष्टार्थं पूर्वं दत्तं सन्निपत्योपकारकस्य उदाहरणं दत्तं तथापि स्पष्टार्थमुक्तम् इतरत्र तु व्रीहिन् प्रोक्षति इति वाक्यमेव व्रीहिपदेन अपूर्वसाधनलक्षणां कृत्वा कृतौ विनियोग वाक्यादिकमस्ति खलु वाक्यमस्ति गमस्ति तत्सर्वं प्रकरणापेक्षया प्रबलम् तर्हि अत्र विनियोजकं प्रमाणं सन्निपत्योपकारकस्थाने किमस्ति वाक्यादिकं तेन किं जातं वाक्यादिर्नाम एवं विपरीतरूपेण स्वीकर्तव्यं वाक्यं प्रकरणम् इति नास्ति वाक्यं लिङ्गं किमर्थं वाक्ये ग्रन्थे वाक्यं पदं प्रयुक्तम् इत्यतः वाक्यं लिङ्गं श्रुति वाक्यम् एव व्रीहिपदेन अपूर्वसाधनलक्षणां कृत्वा बहुधा ह्यः दर्शितं खलु प्रोक्षणं व्रीहिस्वरूपार्थं न क्रियते खलु व्रीहीणम् आकारसम्पादनार्थं बाहर चिल्का है इधर चावल है इधर का धान बनाने के आकार स्वरूपार्थं नास्ति अपि तु किमर्थम् अपूर्व साधनत्वार्थम् इत्युक्तम् अपूर्व साधनीभूत व्रीह्युद्देशेन इत्यादिकम् उक्तम् अपूर्व साधनलक्षणां कृत्वा कृतौ विनियोजकं यागे विनियोगं सम्पादयति अङ्गिभावसम्बन्धं कल्पयति इति बलीयत्वम् एवं प्रबलप्रमाणेन बोध्यते इत्यतः प्राबल्यम् आगतम् यदुक्तं पुनः अन्यः न्यायः प्रदर्शितः किम् अङ्गगुणविरोधे तादर्थ्या
इति उक्तम्। अङ्गगुणप्रधानगुणयोर्मध्ये यदा विरोधो भवति तदा प्रधानगुणः स्वीकार्यः इति तेन दर्शितम्। तदर्थम् उच्यते इति न्यायेन दुर्बलत्वम् इति तत् असत्। भवता यदुक्तं तत् असत् न युक्तम्। किमर्थं? न हि व्रीह्याद्युद्देशेन विधीयमानं प्रोक्षणादि तदर्थं भवति। खलु प्रोक्षणं क्रियते व्रीह्युद्देशेन, व्रीहिं प्रोक्षति वाक्येन सः व्रीहिं प्रति, परन्तु न तदर्थं। तदर्थं नाम व्रीहिस्वरूपार्थं न, व्रीहिस्वरूपार्थं प्रोक्षणं न क्रियते। भवति तत्स्वरूपे अनर्थक्या, तत्स्वरूपे व्रीहिस्वरूप, खलु व्रीहिस्वरूपस्य सम्पादनार्थं प्रोक्षणं न किमर्थं क्रियते इत्युक्ते किन्तु तत् संस्कारद्वारा कृत्वर्थमेव यागार्थं क्रियते। यागं प्रति अङ्गं व्रीहि, तादृशव्रीहिं प्रति प्रोक्षणं क्रियते। तर्हि प्रोक्षणं किमर्थं कृतं? व्रीहीणां स्वरूपार्थं नास्ति, न कृतम्, आकारसम्पादनार्थं न कृतम्, अपि तु यागार्थं कृतं। यागार्थम् इत्युक्ते कृत्वर्थं, खलु यागमुद्दिश्य क्रियते चेत् कृत्वर्थं, फलमुद्दिश्य क्रियते चेत् पुरुषार्थं। किन्तु तत्संस्कारद्वारा तत् नाम किं स्वीकर्तव्यं? तत्पदेन प्रोक्षणं वा? प्रोक्षणं संस्करोति वा व्रीहि? तत् संस्कारद्वारा तत्र संस्कारं जनयति। तत्र व्रीहिषु व्रीहि संस्कारद्वारा व्रीहिं प्रोक्षति इति वाक्यं खलु। व्रीहि संस्कारद्वारा यागं प्रति उपकरोति, कृत्वर्थः भवति। सन्निपत्योपकारकाणाम् उत्पत्त्यपूर्वप्रयुक्तत्वस्य वक्ष्यमाणत्वात् अग्रे उच्यते। प्रयोजकं किं, प्रयोज्यं किं, खलु किं प्रयुक्तत्वम् इति विचारः अग्रे चलति, अग्रिमकक्षायां भवति। एवम् एवम् व्रीह्यादि उद्देशेन विधीयमानं प्रोक्षणादि तदर्थं भवति, तत्स्वरूपे अनर्थक्यात् तु तत्संस्कारद्वारा कृत्वर्थमेव। सन्निपत्योपकारकाणाम् उत्पत्त्यपूर्वप्रयुक्तत्वस्य वक्ष्यमाणत्वात् अग्रे उच्यते। किम् उच्यते? उत्पत्त्यपूर्वप्रयुक्तत्वं नाम उत्पत्त्यपूर्वं प्रयोजकं, खलु कं प्रति? सन्निपत्योपकारकाणां, सन्निपत्योपकारकाणाम् उत्पत्त्यपूर्वप्रयुक्तत्वं षष्ठीत्वमस्ति। सन्निपत्योपकारकाणां षष्ठी अस्ति, अग्रे प्रयुक्तत्वं, प्रयुक्तत्वस्य त्वमस्ति, निष्कासनीयं। किं कर्तव्यं? सन्निपत्योपकारकम् उत्पत्त्यपूर्वप्रयुक्तम् अनुष्ठेयं, खलु उत्पत्त्यपूर्ववशात् अनुष्ठेयं, तदर्थम् अनुष्ठेयम्। अतः उभयविधमपि अङ्गजातं कृत्वर्थम्। इदानीं किं जातं? समप्राबल्यम् आगतम्। सन्निपत्योपकारकस्य अनुष्ठानं किमर्थं क्रियते? प्रधानार्थं क्रियते, साक्षात् वा परम्परया वा, प्रधानार्थमेव, यागार्थं क्रियते। आराधोपकारकाणाम् अनुष्ठानं किमर्थं क्रियते? प्रधानार्थमेव क्रियते। प्रयाजस्य अनुष्ठानं किमर्थं? दर्शपूर्णमासार्थम्। आराधोपकारकस्य अनुष्ठानं प्रधानार्थं। तर्हि सन्निपत्योपकारकस्य अनुष्ठानं प्रधानार्थम्, आराधोपकारकाणाम् अनुष्ठानमपि प्रधानार्थं। तर्हि किं सभी लोग क्या है? मेले का चेला, चेला का ऐसा नहीं, ठीक है नहीं, परंपरा नास्ति। तर्हि किं जातं? प्रधानं प्रत्येव सर्वे कृत्वर्ता। अङ्गजातं उभयमपि अङ्गजातं, उभयम् अङ्गजातं, जातं नाम समूहः। यद् अङ्गसमूहः अस्ति, कीदृशसमूहः? सन्निपत्योपकारकसमूहः, आराधोपकारकसमूहः। उभयपदेन द्वैविध्यं स्वीकर्तव्यं, गुणकर्म एवं प्रधानकर्म। उभयविधमपि अङ्गजातं कृत्वर्थम् एव इति न अवसरः। पूर्वं न्यायः प्रदर्शितः। सन्निपत्योपकारकम् इत्युक्ते अङ्गगुणः भवति, आराधोपकारकं नाम अङ्गं भवति, आराधोपकारकं नाम प्रधानाङ्गं भवति। अङ्गगुण प्रधानगुणयोः तस्य न्यायस्य सारः एव न भवति। किमर्थं? साम्यता अस्ति अत्र, अङ्गाङ्गं नास्ति, सर्वे साक्षात् प्रधानं प्रति
अतः अंगगुण न्यायावतारः। प्रयाजस्य अनुष्ठानेन अदृष्टं भवति। अस्यापि अनुष्ठानेन केवलं मध्ये विद्यमानस्य प्रोक्षणादिकर्मणः अनुष्ठानेन अदृष्टं भवति। प्रधानकर्म अन्यत्, गुणकर्म अन्यत्। तयोर्मध्ये भेदः, क्रियारूपस्य अङ्गस्य भेदः अस्ति खलु। गुणकर्म प्रबलं, सन्निपत्योपकारकं प्रबलम् इत्येव उक्तम्। नैव तत्र पूर्वपक्षिणा ये बहवः दृष्टान्ताः दर्शिताः खलु। भवता उच्यते सन्निपत्योपकारकं प्रबलम् इति, आराधोपकारकं मम दृष्ट्या प्रबलम् इति तेन दर्शितं। तर्हि द्वन्द्वि दीयते। तेन यदुक्तं तत् समीचीनं नास्ति इति प्रदर्शनीयं। तदर्थं सिद्धान्तः कः? सन्निपत्योपकारकं प्रबलम् इत्येव। भवता एवम् उक्तं तद् अनुचितम्। अयं सिद्धान्तो नास्ति। गुणकर्मणः अपेक्षया प्रधानकर्म प्रबलम् इति सिद्धान्तो नास्ति। पूर्वपक्षिणा यत् दर्शितं तत्र भवता यदुक्तं तत् एकवारं पठ्यताम्। अतः उभयविधमपि अङ्गजातं कृत्वर्थम् एव इति न अङ्गगुणविरोधन्यायावतारः। अङ्गगुणविरोधन्यायेन तेन किमुक्तम्? आराधोपकारकं प्रबलम् इत्युक्तं। तन्नास्ति भवता उक्तम्। दीक्षणीयादेः पर्वानुग्रहस्तु दीक्षणीयाद्यर्थः एव, तस्य तदपूर्वप्रयुक्तत्वात्। दीक्षणीया प्रति अङ्गम् इत्युक्तं। दीक्षणीयादेः पर्वानुग्रहस्तु, दीक्षणीया नाम अङ्गम्, इष्टहोमस्य अङ्गं भवति। य इष्ट्या पशुना सोमेन वा यजेत इत्यत्र यदि तर्हि किं जातं? दीक्षणीयां प्रति पर्वानुग्रहः, अमावास्यानुग्रहः, कालानुग्रहः यदा क्रियते तस्मिन् काले दीक्षणीयायाः अनुष्ठानं यदा क्रियते तदा किं भवति? दीक्षणीयाद्यपूर्वार्थम् इति खलु। अतः युक्तं साक्षात् प्रधानाङ्गेन प्रधानपर्वानुग्रहेण सह बाध्यते। प्रधानस्य अङ्गं भवति चेत् मम सोमयागस्य अनुष्ठानं पर्वकाले कर्तव्यम्। अङ्गस्य पर्वानुग्रहः कर्तव्यः, तर्हि दीक्षणीयायाः अनुष्ठानम् अमायं कर्तव्यं खलु। तदा अङ्गगुणविरोधन्यायः गतः। कस्यापि अनुष्ठानं पर्वणि, प्रधानस्यापि अनुष्ठानं पर्वणि इत्युक्ते न भवति। किमर्थम्? एकदिनसाध्यः यागो नास्ति, पञ्चदिनात्मकः खलु। दीक्षणीया कदा भवति? आदौ भवति चतुर्थदिने, पञ्चमदिने सोमयागः, पञ्चमदिने सोमयागः इत्यतः एकस्मिन् दिने दीक्षणीयायाः अपि अनुष्ठानं, सोमया प्रधानस्यापि अनुष्ठानं। तर्हि कस्य अनुष्ठानम् इत्युक्ते प्रधानगुणः प्रबलः, अतः पर्वणि सोमयागस्य अनुष्ठानं। प्रधानपर्वान् अनुग्रहेण सह बाध्यते। तत्सिद्धं सन्निपत्योपकारकस्य आराधोपकारकात् बलि। सन्निपत्योपकारकं प्रबलम्, आराधोपकारकस्य नाम प्रधानकर्मणः अपेक्षया गुणकर्म प्रधानं प्रबलम्। एतावदलम्। धन्यवादाः। एतावता एकादशे हणि आद्य प्रातः कक्षा तावत् समाप्ता भवति। अस्याः कक्षायाः आद्यक्ष्यं वोढुं शिवरामभट्टमहाभागान् प्रार्थितवन्तः। ते समागताः सन्ति। महावैयाकरणाः इमे। तेभ्यः सादरं स्वागतं वदामः। कृपया एवम् अस्माकं श्रीरामः तावत्पर्यन्तं पाठितवन्तः, तानपि आह्वयामि। कृपया उपविशतु।
अध्यक्षान् शिवरामभट्टान् सम्प्रार्थये छात्रेभ्यः चित्राणि वाक्यानि अग्राह्यानि। सर्वेभ्यो नमः। विद्वन्नदीव्रातसहस्रपूर्णं तथा सहस्रप्रभुरत्नपूर्णं वेदादिवाक्यार्थतरङ्गलोलं सभासमुद्राय पञ्चम विराजमानाः मीमांसाविभागस्य अध्यक्षाः आचार्याः ESR नारायणं महाभागाः, एवमेव मम मित्रमणयः सहपाठिनश्च डॉक्टर श्रीराम AS महाभागाः, उपमञ्चं विराजमानाः अधिजिगांसमानाः छात्राः शोधछात्राः सर्वानपि अभिवन्द्य किञ्चित् विवक्ष्यामि। मीमांसकः इति मीमांसाम् अधीते वेदवा। मीमांसकः इति भवद्भिः प्रथमदिने एव पठितं स्यात्। कर्मादिभ्यो वुन् इति सूत्रेण वुन् प्रत्यये अधीते वेद इत्यर्थे वुन् भवति। तत्र अधीते अहमपि मीमांसा छात्रः, अतः अधीते इत्यर्थे वुन् प्रत्ययं स्वीकरोमि। तो हि वेद इत्यत्र ममापि सन्देहः। यः जानाति सम्यक् सः एव वेद अर्थे प्रत्ययम् अर्हति। अतः अर्धमीमांसकः इति कदाचित् तत्र शास्त्रान्तरेष्वपि मीमांसा विषयाः आर्थिकाः आगच्छन्ति। व्याकरणेपि भूषणसारादिषु प्रमेयग्रन्थेषु आख्यातार्थविचारः, धात्वर्थविचारः एवं नैके मीमांसासम्बद्धाः विचाराः व्याकरणशास्त्रेष्वपि नाम व्याकरणग्रन्थेष्वपि आयान्ति। तत्र किञ्चित् विषयमधिकृत्य वक्तुमिच्छामि। एतावत्पर्यन्तं भवद्भिः प्रतिपङ्क्ति तत्र अध्ययनं विहितम् अङ्गादिविषयेषु। किञ्चित् आख्यातार्थविषये वक्ष्यामि। कदाचित् चर्वितचर्वणोपि भवितुमर्हति, परन्तु किञ्चित् व्याकरणदृष्ट्यापि मीमांसाशास्त्रे प्रवेशः क्रियते। भवद्भिः मीमांसाशास्त्रे व्याकरणविचारः अवलोकितः, मया व्याकरणशास्त्रे मीमांसाविचारः किञ्चित् अवलोक्यते। तत्र नाधिकः समयः स्वीक्रियते, यतोहि मम अग्रिमकक्षापि अस्ति। इदानीं भावप्रधानमाख्यातं सत्त्वप्रधानानि नामानि इति निरुक्तकारेण उक्तमस्ति, वयं जानीमः। आख्यातपदेन तिङन्तम् इत्यपि स्वीक्रियते, तिङ् इत्यपि स्वीक्रियते। भावप्रधानमाख्यातम् इत्यत्र तिङन्तम् इति। आख्यातार्थः भावना इति तत्र आख्यातं नाम तिङ्। तिङर्थः कः चेत् वैयाकरणैः कर्तृकर्मसङ्ख्याकालाः उच्यन्ते। तिङर्थः कर्ता कर्म संख्या कालः एवं रूपेण। मीमांसकैः आख्यातार्थः भावना इति अङ्गीक्रियते। वैयाकरणानां मीमांसकानाञ्च व्यापारमुख्यविशेष्यकबोधे समानता वर्तते। व्याकरणाः अपि व्यापारभावनामुख्यविशेष्यकबोधमेव स्वीकुर्वन्ति, एवं मीमांसकाः अपि भावनामुख्यविशेष्यकबोधमेव अर्थं स्वीकुर्वन्ति। परन्तु वैलक्षण्यं कुत्र इत्युक्ते आख्यातार्थः भावना इति मीमांसकानां मतम्, आख्यातार्थः कर्ता कर्म संख्याकालः एवं रूपेण वैयाकरणानां मतम्। अत्र वैलक्षण्यम् अस्ति। तर्हि इदानीं तत्र पूर्वपक्षः भवति, क्वचित् नाम एवं मीमांसकमते भावना, वैयाकरणानां मते कर्ता, एवं रूपेण वैलक्षण्यं कथं? तत्र प्रमाणं किम्? आख्यातार्थः कर्ता अथवा कर्म इति वक्तुं प्रमाणं किम्? यतोहि मीमांसकानां मते तत्र आक्षेपात् कर्ता लभ्यते। आख्यातार्थः भावना, कर्ता तु आक्षेपलभ्यः अथवा लक्षणया वा लभ्यते। तर्हि लक्षणया प्रतीते संभवात् अथवा आक्षेपात् कर्तुः कर्मणश्च प्रतीते संभवात् आख्यातार्थः कर्ता अथवा कर्म इति प्रतिपादयितुं किं प्रमाणम् इति तत्र पूर्वपक्षः भवति। अनन्तरं वैयाकरणैः उच्यते
अस्माकं तु सूत्रमेव प्रमाणं। वयं सर्वे लक्षणैकचक्षुष्काः। अतः यद् यः पाणिनिराह तः कर्मणि च भावे चाकर्मकेभ्यः इति सूत्रं तदेव अस्माकं प्रमाणं। तत्र कर्तरि कृत् इति सूत्रस्य अनुवृत्तिर्भवति। अतः कर्तरि आदेशाः भवन्ति। लकारादेशाः इत्युक्ते तिबादयः कर्तरि भवन्ति इति सूत्रमेव प्रमाणम् इति समाधानम् उच्यते। वस्तुतः यथा वाक्यपदे उक्तं तस्यार्थवादरूपाणि निश्चिता स्वविकल्पजाः एकत्विनां द्वैतिनां च प्रवादा बहुधा मताः इति वाक्यपदे उच्यते। अतः एते सर्वेपि वादाः विवादाः सिद्धान्ताः स्वविकल्पजाः भवन्ति, नाम स्वबुद्ध्यनुसारं प्रतिपादिताः भवन्ति। अतः तत्र वादो वा विवादो वा निराकरणं वा कोलाहलो वा तिरस्कारो वा एते सर्वेपि ज्ञानार्थाः एव। तत्र कोलाहलः इति केनापि युद्धं न क्रियते, कस्यापि मारणं न क्रियते, केवलं ज्ञानार्थाः एव एते वादाः सृष्टाः, तत्र भगवता एव सृष्टाः। वेदेनैव एतादृशवादाः सृष्टाः सन्ति। तो वा इमानि भूतानि जायन्ते इति उच्यते। यतः इति पदेन भिन्नभिन्नशास्त्रज्ञाः भिन्नभिन्नान् अर्थान् स्वीकुर्वन्ति। अतः तत्र वेदः एव एतादृशान् वादान् सृजति। अतः वेदः एव सर्वेषां प्रमाणमस्ति, वयम् अङ्गीकुर्मः। इदानीं लःकर्मणि च भावे चाकर्मकेभ्यः इत्यत्र कर्तरिकृति इति अनुवृत्तिर्वर्तते सूत्रस्य। अतः कर्तृर्थे कृत् भवति, नाम आख्यातार्थः कर्ता इति वैयाकरणानां मतं सूत्रप्रामाण्यात्। तर्हि पुनः प्रश्नः भवति, कर्तृत्वं कर्मत्वम् इति स्वीक्रियताम्। कर्तृपदं कर्तृत्वपरं, कर्मपदं कर्मत्वपरं। कर्तृत्वम् इत्युक्ते कृतिः, कर्मत्वम् इत्युक्ते फलम् एवं भवतु इति चेत् तत्र वैयाकरणैः समाधानम् उच्यते अनन्यलभ्यो हि शब्दार्थः इति न्यायः अस्ति। फलव्यापारयोर्धातुः आश्रये तु तिङस्मृताः फले प्रधानं व्यापारस्तिङर्थस्तु विशेषणम् इति वैयाकरणानां मतं। तत्र फलव्यापारयोः धातुलभ्यत्वात् पुनः तच्छक्तिकल्पना अयोग्या। नाम फलं तथा व्यापारः धात्वर्थः, पुनः फलं तथा व्यापारः आख्यातार्थः इति वक्तुं प्रमाणं नास्ति इति एवं रूपेण तत्र पुनः समाधानम् उच्यते। पुनश्च इदानीं लःकर्मणि च भावे चाकर्मकेभ्यः इत्यत्र कर्तरिकृत् इति अनुवृत्तं कर्तरि इति अर्थं बोधयति। यदि अत्र कर्तृत्वं कर्मत्वम् एवं स्वीक्रियेत तर्हि पूर्वसूत्रस्य नाम अनुवृत्तेः विरोधः। कर्तरिकृत् इति उच्यते कर्तरि एव लकाराः लादेशाः भवेयुः इति समानार्थत्वं तुल्ययोगक्षेमं तत्र भवति। अन्यथा कर्तरिकृत् इत्यत्र कर्तृर्थे, लःकर्मणि च इत्यत्र कर्तृत्वे अर्थे, एवं चेत् परस्परं वैरुध्यं भवति इति तत्र कश्चन विचारः। पुनः तत्र धात्वर्थः व्यापारः फलं तथा व्यापारः इति अर्थः अपि उच्यते। इदानीं तस्मिन् वदामि। इदानीं यथा मीमांसकानां कृतां कर्तृत्वं नाम कर्तरि कृत् इति मीमांसकाः अपि अङ्गीकुर्वन्ति। तथैव आख्यातार्थः अपि कर्ता इति स्वीक्रियताम्। कः क्लेशः? भावना आक्षेपेण लभ्यताम्। यथा भावना आख्यातार्थः इति उच्यते, कर्ता आक्षेपलभ्यः इति मीमांसकैः उच्यते, तद्विपरीततया स्वीक्रियताम्। नाम आख्यातार्थः कर्ता एव, भावना आक्षेपेण लभ्यते इति उच्यताम्। तथा चेत् प्राधान्यं न स्यात्। तो हि आख्यातार्था भावना भावनामुख्यविशेषकबोधः इति स्वीक्रियते मीमांसकैः। तर्हि भावनामुख्यविशेषकबोधः न स्यात् आक्षेपस्य अप्राधान्यात् इति चेत् तथा वक्तुं न शक्यते। यतोहि आक्षेपलभ्यस्यापि अर्थस्य मीमांसकैः प्राधान्यम् अङ्गीकृतं। तो हि घटमानय इत्यादिषु घटत्वं घटः, यतोहि जातिपक्षवादिनः मीमांसकाः तत्र जात्याक्षिप्तव्यक्तेः प्राधान्यम् अङ्गीक्रियते।
तद्वत् अत्रापि अङ्गीकर्तुं शक्यते आक्षिप्तस्य प्राधान्यं नास्ति इति वक्तुं न शक्यते अतः भावना आक्षेपेण स्वीक्रियतां कर्तरि लादेशाः भवन्ति इति स्वीक्रियता एवं रूपेण तत्र चर्चाः भवन्ति नैके विषयाः सन्ति परन्तु अग्रे कक्षा अस्ति इति कारणेन अहं तत्रैव विरमामि अवसरं प्रदत्तवन्तः आयोजके नारायणमहोदयेभ्यः धन्यवादान् वितनोमि पुनः अन्तिमावसरे पुनः विस्तृतरूपेण चर्चां करिष्यामः धन्यवादः सर्वे धन्यवादाः आचार्यैः स्पष्टमुक्तं यत् अस्माभिः अधुना पश्यन्तु वेदान्तशास्त्रम् अधीतं भवति वेदान्तशास्त्रम् अधीतमिति कृत्वा मोक्ष एव अस्माभिः अपेक्षते वा नैव मया धनं प्राप्तव्यम् उद्योगः प्राप्तव्यः अतः सर्वत्र ज्ञानार्थं व्युत्पत्त्यर्थमेव कुल प्रवृत्तिः न तु केवलम् अत्र अधुना मीमांसकोऽपि नास्ति वैयाकरणोऽपि नास्ति एवं नैयायिकोऽपि नास्ति कोऽपि नास्ति अधुना सर्वे के भक्ताः सन्ति आस्तिकाः सन्ति आस्तिकाश्च किमपेक्षन्ते इति चेत् धनम् ऐहिकं फलमेव अपेक्षन्ते सर्वेपि ऐहिकं फलमेव अत्र मम मित्राणि किं कुर्वन्ति श्रीवेङ्कटेश्वरस्वामिनः सविधे प्रार्थय नाम परीक्षार्थं यावत् फीस् दीयते तद् भवतः उण्डियल् मध्ये समर्पयामः मम उत्तीर्णतां प्रापयतु इति यतः एवं जातं सर्वत्रापि ऐहिकफले एव प्रवृत्तिः अतः व्युत्पत्त्यर्थमेव अत्र वैयाकरणखण्डनं वा मीमांसाखण्डनं वा नैयायिकखण्डनं वा नैव क्रियते व्युत्पत्त्यर्थमेव ज्ञानप्राप्त्यर्थमेव अस्माकं प्रवृत्तिः एतदेव एतैः सुष्ठोक्तम् अतः सन्तोषार्थं विमर्शति मुहुः सद्भिरध्यात्मविद्याम् इत्युच्यते अध्यात्मविद्यानां उपलक्षणं नाम सर्वाण्यपि शास्त्राणि अस्माभिः विचार्यन्ते तत्र कारणं तु वादकुतूहलः कौतूहलं हि सर्वेषां भवति सन्तोषार्थमेव अतः तदर्थमेव एवं तदर्थं बहवः छात्राः आगच्छन्ति चेत् सन्तोषाय भवति एवम् अत्र आगतवद्भ्यः अध्यक्षवर्गेभ्यः शिवरामभट्टमहोदयेभ्यः धन्यवादान् प्रणामांश्च समर्पयामः अस्माभिः कक्षा समाप्ता भवति सायङ्काले 5 भविष्यति सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्तिः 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 हरिः ॐ यथा पूर्वं सर्वम् अनन्तरम् एकं छायाचित्रार्थं सर्वे आगच्छन्ति।